दशकं 60 मदनातुरचेतसोऽन्वहं भवदङ्घ्रे द्वयदास्य काम्यया यमुनातटसीं सैकतीं तरलाक्ष्यो गिरिजां समार्चिचन् तव नाम कथारता समं सुदृशप्रातुरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रताः तरलाक्षीरभिवीक्षता भवान् करुणामृदुलो नदीतटं समयासि तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननास्वथो वनिता स्वम्बरजालवन्तिके निहितं परिगृह्य भूरुः विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वसुदृशो यथायथम् इति नर्म मृदुस्मिते त्वयि ब्रुवते व्यामुमुहे वधूजनैः अयि जीव चिरं किशोरनस्तव दासीरवशीकरोषि किं प्रदिशाम्बरम् अम्बुजे क्षणेति उदितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरमप्यदामुदा विदितं ननु वो मनीषितं वदितारस्विह योग्यमुत्तरं यमुना पुलिने सचन्द्रिकाः क्षणदायेत्यबलास्त्वमूचिवान् उपकर्ण्य भवन्मुखच्युतं मधुनिष्यन्ति वचो मृगीदृशः प्रणयादयि वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकलामयावलिम् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।